अध गणेश अष्टोत्तरशतनामावलिः ॐ विनायकाय नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ गणेश्वराय नमः ॐ स्कन्दाग्रजाय नमः ॐ अव्ययाय नमः ॐ पूताय नमः ॐ दक्षाय नमः ॐ अध्यक्षाय नमः ॐ द्विजप्रियाय नमः ॐ अग्निगर्वच्छिदे नमः ॐ इन्द्रश्रीप्रदाय नमः ॐ वाणीप्रदायकाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ शर्वतनयाय नमः ॐ शर्वरिप्रियाय नमः ॐ सर्वात्मकाय नमः ॐ सृष्टिकर्त्रे नमः ॐ देवानीकार्चिताय नमः ॐ शिवाय नमः ॐ सिद्धिबुद्धिप्रदाय नमः ॐ शान्ताय नमः ॐ ब्रह्मचारिणे नमः ॐ गजाननाय नमः ॐ द्वैमातुराय नमः ॐ मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशनाय नमः ॐ एकदन्ताय नमः ॐ चतुर्बाहुवे नमः ॐ चतुराय नमः ॐ शक्तिसंयुताय नमः ॐ लम्बोदराय नमः ॐ शूर्फकर्णाय नमः ॐ हरये नमः ॐ ब्रह्मविदुत्तमाय नमः ॐ काव्याय नमः ॐ ग्रहपतये नमः ॐ कामिने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ पाशाङ्कुशधराय नमः ॐ चण्डाय नमः ॐ गुणातीताय नमः ॐ निरञ्जनाय नमः ॐ अकल्मषाय नमः ॐ स्वयंसिद्धाय नमः ॐ सिद्धार्चितपदाम्बुजाय नमः ॐ बीजापूरफलासक्ताय नमः ॐ वरदाय नमः ॐ शाश्वताय नमः ॐ कृतिने नमः ॐ द्विजप्रियाय नमः ॐ वीतभयाय नमः ॐ गदिने नमः ॐ चक्रिणे नमः ॐ इक्षुचापद्धृते नमः ॐ श्रीदाय नमः ॐ अजाय नमः ॐ उत्पलकराय नमः ॐ श्रीपतिस्तुतिहर्षिताय नमः ॐ कुलाद्रिभेत्रे नमः ॐ जटिलाय नमः ॐ चन्द्रचूडाय नमः ॐ अमरेश्वराय नमः नागयज्ञोपवीतिने नमः ॐ कलिकल्मषनाशनाय नमः ॐ स्थूलकण्ठाय नमः ॐ स्वयंकर्त्रे नमः ॐ सामघोषप्रियाय नमः ॐ पराय नमः ॐ स्थूलतुण्डाय नमः ॐ अग्रगण्याय नमः ॐ धीराय नमः ॐ वागीशाय नमः ॐ सिद्धिदायकाय नमः ॐ दूर्वाभिल्वप्रियाय नमः ॐ कान्ताय नमः ॐ पापहारिणे नमः ॐ समाहिताय नमः ॐ आश्रितश्रीकराय नमः ॐ ॐ सौम्याय नमः ॐ भक्तवाञ्छितदायकाय नमः ॐ शान्ताय नमः ॐ अच्युतार्च्याय नमः ॐ कैवल्याय नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ ज्ञानिने नमः ॐ दयायुताय नमः ॐ दान्ताय नमः ॐ ब्रह्मद्वेषविवर्जिताय नमः ॐ प्रमत्तदैत्यभयदाय नमः ॐ व्यक्तमूर्तये नमः ॐ अमूर्तिमते नमः ॐ शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसाय नमः ॐ स्वलावण्यसुधासारचितमन्मथविग्रहाय नमः ॐ समस्तजगदाधाराय नमः ॐ मायिने नमः ॐ मूषिकवाहनाय नमः ॐ रमार्चिताय नमः ॐ विधये नमः ॐ श्रीकण्ठाय नमः ॐ विबुधेश्वराय नमः ॐ चिन्तामणिद्वीपपतये नमः ॐ परमात्मने नमः ॐ गजाननाय नमः ॐ हृष्टाय नमः ॐ तुष्टाय नमः ॐ प्रसन्नात्मने नमः ॐ सर्वसिद्धिप्रदायकाय नमः इति गणेश अष्टोत्तरशतनामावली सम्पूर्णम्